వెల్కమ్ టు ఈపిజి పాఠశాల. ఈపిజి పాఠశాలాయాః కృతే సర్వేభ్యః ప్రథమతః స్వాగతం యాహరామి. అహం ఎస్ఎల్పి ఆంజనేయ శర్మ. అద్య అర్థవద్గ్రహణే నానర్థకస్య ఇతి పరిభాషాం అధ్యాపయామి. తత్ర ఆదౌ పాఠ్యాంశస్య ముఖ్యాః అంశాః ఏవం సంతి: అవతరణికా గ్రంథ విచారః, అర్థవద్గ్రహణ పరిభాషాయాః అర్థః, తత్పరిభాషాశ్రయణస్య ఫలం, ఏతదనాశ్రయణే దోషః, సూత్రకారరీత్యా అస్యాః పరిభాషాయాః సిద్ధిః, భాష్యకారరీత్యా అస్యాః పరిభాషాయాః మూలం, అత్ర పరిభాషాయాం అర్థశబ్దేన కీదృశస్య అర్థస్య గ్రహణం, క్వచిత్ అస్యాః పరిభాషాయాః సంకోచః, అర్థాత్ ఇయం పరిభాషా వర్ణగ్రహణేషు న ప్రవర్తతే ఇత్యేవం రూపేణ. అత్ర ప్రమాణం ఉపోద్ఘాతః: వ్యాకరణశాస్త్రోపాత్తః శబ్దః కదాచిత్ అర్థవాన్, కదాచిత్ అనర్థకశ్చ భవతి, తదా కస్య గ్రహణం కార్యం ఇతి శంకా వర్తతే. ఏతత్ పరిభాషాశ్రయణేన ప్రా ఊఢః ఇత్యత్రైవ వృద్ధిః భవతి, నతు ప్రా ఊఢవాన్ ఇత్యత్ర ఇతి నిర్ణయః భవతి. ఏషా పాణినిసూత్రార్థభూతా, భాష్యకారేణ తు అన్యథా సాధితా. అత్ర అర్థశబ్దేన లోకప్రసిద్ధార్థః శాస్త్రకృత్కల్పితార్థశ్చ గృహ్యతే. వర్ణగ్రహణే ఇయం పరిభాషా న ప్రవర్తతే, అతయేవ ఇతి ఉవాచ ఇత్యత్ర అనర్థకేపి ఇకారే ఇకోయణచీతి యణాదేశః ప్రవర్తతే. ప్రథమతః పరిభాషా అవతరణికా గ్రంథ విచారః. అస్మాభిః సిద్ధాంతకౌముదీ అధ్యయనకాలే ఏవ స్వం రూపం శబ్దస్య శబ్దసంజ్ఞా, స్వం రూపం శబ్దస్య శబ్దసంజ్ఞా ఇతి సూత్రం అధీతం. తద్వారా వ్యాకరణశాస్త్రే యా సంజ్ఞా సా ఏవ శాస్త్రసంకేతితం ఆదైజ్రూపార్థం బోధయతి. అన్యే లోకప్రసిద్ధాః అజ్ఞాదిశబ్దాస్తు స్వీయ ఆనుపూర్వీ మాత్రం బోధయంతి ఇతి జ్ఞాతం. తత్ర సందేహః జాయతే ప్రాదూహోఢోఢ్యేషైష్యేషు ఇతి వార్తికే ఊఢశబ్దః ప్రయుక్తః అస్తి. తత్ర ప్రశబ్దాత్ ఊఢశబ్దే పరే పూర్వప్రయోః స్థానే వృద్ధిర్భవతి ఇతి తద్వార్తికస్య అర్థః. తత్ర ఊఢశబ్దః అపి ఆనుపూర్వీ మాత్రం బోధయతి. తథా చ ఊఢ ఇత్యానుపూర్వీ యత్ర వర్తతే తత్ర సర్వత్రాపి వృద్ధిః ప్రాప్నోతి. కథమితి చేత్, ప్ర ఊఢ ఇత్యత్ర ఊఢశబ్దః ఊఢ ఇత్యానుపూర్వీ అస్తి. తత్ర పూర్వపరయోః అకార ఊకారయోః స్థానే వృద్ధౌ ప్రౌఢః ఇతి భవతి. ఏవం ప్ర ఊఢవాన్ ఇత్యత్రాపి ఊఢ ఇతి ఆనుపూర్వీ అస్తి, అతః తత్రాపి వృద్ధౌ ప్రౌఢవాన్ ఇతి అనిష్టం ప్రాప్నోతి. యతో హి శాస్త్రకర్తృణాం ప్రౌఢవాన్ ఇతి రూపం నేష్టం, కింతు ఆద్గుణః ఇతి సూత్రేణ గుణే ప్రౌఢవాన్ ఇత్యేవ రూపం ఇష్టం శాస్త్రకర్తృణాం. పరంతు అత్ర స్వం రూపం శబ్దస్య శబ్దసంజ్ఞా ఇతి సూత్రబలాత్ యదా లోకప్రసిద్ధ లోకే ప్రయుక్త శబ్దాః ఆనుపూర్వీ మాత్రం బోధయంతి, తదా ఊఢ ఇత్యానుపూర్వీ మాత్రే పరే వృద్ధేర్ విధానాత్ ఉభయత్రాపి వృద్ధిః ప్రాప్నోతి ఇతి శంకా జాయతే. పరంతు సా శంక కథం వారణీయా ఇతి
प्रश्ने जाते तादृश तत्समाधानपरतया परिभाषेन्दुशेखरे अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषा अवतारिता। क्वचित् अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इत्यपि दृश्यते, अर्थवद्ग्रहणे नानर्थकस्य इत्यपि दृश्यते। अस्याः परिभाषायाः अर्थः एवमस्ति, अर्थवतः शब्दस्य ग्रहणे सम्भवति सति अनर्थकस्य शब्दस्य ग्रहणं न कर्तव्यम् इति। अर्थात् एतत् सूत्रविहितं तत्तत् सूत्रविहितम् इत्युक्ते अग्नेर्ढक् इत्यादि तत्तत् सूत्रविहितं कार्यम् अर्थवच्छब्दे एव कर्तव्यं, न तु अनर्थके शब्दे इति तस्य भावः। एतत् परिभाषाश्रयणेन पूर्वोक्तशङ्कायाः समाधानम् एवं भवति। यदा अर्थवद्ग्रहणेनानर्थकस्य ग्रहणम् इति परिभाषा स्वीकृता, तदा एतत् सहकारेण प्रादूहोढोढ्येषैष्येषु इति वार्तिकम् ऊढशब्दविषये एवमर्थं बोधयति, प्रशब्दात् अर्थवति ऊढशब्दे परे पूर्वप्रयोः स्थाने वृद्धिः, न तु अनर्थके ऊढशब्दे परे इति। तेन प्र ऊढ इत्यत्र वार्तिकेन वृद्धिर्भवति, प्रौढवान् प्र ऊढवान् इत्यत्र तु वार्तिकेन वृद्धिः न भवति, किन्तु गुण एव इति। एवं रूपेण इष्टसिद्धिः अनिष्टवारणञ्च भवति। तत् कथमिति चेत्, इदानीं वहधातोः क्तप्रत्यये निष्पन्नः ऊढशब्दः, वहधातोः क्तवतु प्रत्यये निष्पन्नः ऊढवच्छब्दः। तत्र ऊढश वहधातोः क्तप्रत्यये यः ऊढशब्दः निष्पन्नः सः वहनकर्म अर्थविशिष्टः, वहनकर्मार्थबोधकः। क्तवतु प्रत्यये कृते यः ऊढवच्छब्दः सः सर्वोपि वहनकर्तृरूपार्थं बोधयति, परन्तु ऊढवच्छब्दैकदेशः ऊढशब्दस्तु कमप्यर्थं न बोधयति, अतः अयम् अनर्थकशब्दः। लोके प्रत्ययः प्रत्ययविशिष्टशब्दः प्रत्ययविशिष्टा प्रकृतिः अर्थं बोधयति, परन्तु प्र ऊढवान् इत्यत्र ऊढ इति यः शब्दः श्रूयते सः क्तवतु प्रत्ययैकदेशतकारेण विशिष्टः प्रकृतिशब्दः, अतः तस्य अर्थः नास्ति। क्तप्रत्यये कृते निष्पन्नः ऊढशब्दस्तु अर्थवानेव, अतः तत्रैव प्रादुहोढोढ्येषैष्येषु इति सूत्रेण वृद्धिर्भवति, प्र ऊढवान् इत्यत्र तु वृद्धिः न भवति। तत्र किन् आद्गुणः इति सूत्रेण गुण एव भवति, एवम् अनिष्टनिवारणम् इष्टसिद्धिश्च भवति इति एतत् परिभाषाश्रयणे फलं सिद्ध्यति। इयं परिभाषायाम् अस्यां प्रमाणम् इत्युक्ते परिभाषासिद्धिप्रकारः, कथम् एषा परिभाषा सिद्धा इति शङ्कायाम् उच्यते। स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रार्थभूता एषा परिभाषा, इत्युक्ते एतेन सूत्रेणैव सिद्धा एषा परिभाषा। कथमिति चेत्, स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रे स्वम् इत्यस्य स्वीय अर्थः इत्यर्थः, रूपम् इत्यस्य आनुपूर्वी इत्यर्थः, तथा च व्याकरणशास्त्रे गृहीतशब्दः स्वीयम् अर्थम् आनुपूर्वीरूपं शब्दस्वरूपम् उभयं बोधयति। अवतरणिकाग्रन्थोक्तरीत्या केवलम् आनुपूर्वी मात्रं न बोधयति, किन्तु आनुपूर्वीं स्वीय अर्थञ्च बोधयति इति सिद्ध्यति। तथा च
वस्तुतः तत्र अर्थ यदि व्याकरणशास्त्रे गृहीतात् शब्दात् आनुपूर्वी स्वीय अर्थः यदि उभयं बोध्यते तत्र कः विशेष्यः कः विशेषणम् इति शंका जायते। तत्र अर्थः यदि विशेष्यः तदा अर्थात् परतया अग्नेर्ढक् इत्यादि सूत्रेण ढगादि प्रत्यय विधानं न संभवति। न कोपि चुल्लीस्थात् अग्नेः परतया ढक् प्रत्ययं योजयितुं प्रभवति। अतः एवम् असंभवः अस्ति इति कृत्वा आनुपूर्वीरूपशब्दस्वरूपं विशेष्यतया स्वीक्रियते, अर्थस्तु विशेषणतया स्वीक्रियते। ततश्च व्याकरणशास्त्रगृहीतशब्दः अग्नेर्ढक् इत्यादि व्याकरणशास्त्रे निर्दिष्टः अग्न्यादिशब्दः अर्थविशिष्टं शब्दस्वरूपं बोधयति इत्यर्थः सिध्यति। हल् वस्तुतः पाणिनिना स्वं रूपसूत्रं किमर्थं कृतम् इत्युक्ते अग्नेर्ढक् इत्यादि सूत्रेषु अग्निशब्दात् लोके इव अर्थ एव प्रतीयते। तथा सति अग्निशब्दात् अग्निरूप अर्थात् ढक् प्रत्ययविधानं न संभवति इति कृत्वा लक्षणया अग्निशब्दः अग्निरूपार्थबोधकात् शब्दात् ढक् प्रत्ययो भवति इत्यर्थं बोधयति। तथा च यथा अग्निशब्दात् ढक् प्रत्ययः तथा अग्निरूपार्थबोधकेभ्यः वह्न्यादिशब्देभ्योऽपि ढक् प्रत्ययः प्राप्नोति। एतदनिष्टम् एतदनिष्टं वारयितुं पाणिनिना इदं सूत्रं कृतम् इत्युक्ते व्याकरणशास्त्रे गृहीतशब्दः अर्थविशिष्टं शब्दमेव बोधयति, तथा च अर्थविशिष्टात् अज्ञादिशब्दादेव ढगादिप्रत्ययाः कार्याः इति नियमं कर्तुं पाणिनिना इदं सूत्रं कृतं। तथा च प्रादुहोढोढ्येषु इत्यादिशास्त्रेष्वपि ये ऊढादिशब्दाः सन्ति तेपि स्वीय अर्थम् आनुपूर्वीञ्च बोधयतः। तत्र अर्थस्य अर्थे परत्वस्य असंभवात् अर्थः विशेषणतया शब्दश्च विशेष्यतया स्वीक्रियते। तथा च वहनकर्मार्थबोधके ऊढशब्दे परे प्रशब्दात् वहनकर्मार्थबोधके ऊढशब्दे परे पूर्वपरयोः स्थाने वृद्ध्यादेशो भवति इत्यर्थः सिध्यति। तथा च प्र ऊढ इत्यत्र ऊढशब्दः वहनकर्मार्थविशिष्टः शब्दः इति कृत्वा तत्रैव वृद्धिर्भवति। प्र ऊढवान् इत्यत्र ऊढशब्दस्तु वहनकर्मार्थबोधको न इति कृत्वा तत्र वृद्धिः न भवति इति। एवं स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रेण योऽर्थः सिद्धः तेनैव इयं परिभाषा सिद्धा इत्युक्ते एतत् सूत्रार्थ अनुवादिका एव एषा परिभाषा इति सिद्धम्। स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रभाष्ये अस्याः परिभाषायाः उल्लेखः एवं दृश्यते। तत्र रूपग्रहणं किमर्थम्? न स्वं शब्दस्याशब्दसंज्ञा भवति इत्येव रूपं शब्दस्य संज्ञा भविष्यति इति उक्तं। तस्य अयं भावः, शब्दस्य स्वं नाम स्वीय आनुपूर्वी एव भवति। स्वीय आनुपूर्वीतः भिन्नं रूपं नास्ति। अतः स्वं शब्दस्याशब्दसंज्ञा इत्युक्ते स्वीय आनुपूर्वी शब्दस्य बोध्या इति अर्थः सिध्यति। अतः पुनः रूपग्रहणं किमर्थम् इति। तत्र उक्तम्, एवं तर्हि सिद्धे यद् रूपग्रहणं करोति तद् ज्ञापयत्याचार्यः अस्ति अन्यत् रूपात् स्वं शब्दस्य इति। किं पुनस्तत् अर्थः?
किम् एतस्य ज्ञापने प्रयोजनम् अर्थवद्ग्रहणे नानर्थकस्य इत्येषा परिभाषा न कर्तव्या भवति इति अनन्तरम् उक्तम्। इत्युक्ते स्वं शब्दस्य शब्दसंज्ञा इत्युक्ते एव स्वं रूपम् इत्यर्थः सिध्यति इति, पुनः रूपग्रहणं व्यर्थं सत्, स्वात् रूपात् अन्यत् स्वम् अस्ति इति ज्ञापयति आचार्यः। रूपात् अन्यत् स्वं शब्दस्य स्वं किम् इत्युक्ते सः अर्थः, तथा च व्याकरणशास्त्रगृहीतः शब्दः रूपम् आनुपूर्वीं स्वं स्वीय अर्थञ्च बोधयति इति तस्य सूत्रस्य अर्थः, तथा च स्वं रूपसूत्रं न केवलम् आनुपूर्वीमात्रं बोधयति किन्तु अर्थम् आनुपूर्वीं च बोधयति। तत्र अर्थे कार्यासंभवात् अर्थः विशेषणं भवति, शब्दस्तु विशेष्यं भवति, तथा च अर्थविशिष्टशब्दः शब्दस्य बोध्यः इति यदा सिध्यति तदा अर्थवद्ग्रहणेन अनर्थस्य ग्रहणम् इति परिभाषा सिध्यति। एतत् सूत्रार्थतया एव सिध्यति। अतः अर्थवद्ग्रहणेन अनर्थस्य इति परिभाषा अपूर्वतया न कर्तव्या भवति इति तद्भाष्ये उक्तम्। अतः एतत् भाष्यरीत्या स्वं रूपसूत्रार्थतया इयं परिभाषा सिद्धा इति ज्ञायते। भाष्यकाररीत्या तु परिभाषासिद्धिप्रकारः अन्यथा वर्तते। भाष्यकारः स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रेण बोधितम् अर्थम् अन्यथा संसाध्य स्वं रूपम् इति सूत्रं प्रत्याख्यातवान्। तत्र कथम् अन्यथा सिद्ध्यति इत्युक्ते, शब्दानां लोकप्रसिद्धे अर्थे यथा शक्तिः अस्ति तथा स्वीय आनुपूर्व्यामपि शक्तिरस्ति। न केवलं व्याकरणे, लोके प्रयुक्तशब्दानामपि एवमेव स्थितिः। अत एव युधिष्ठिरः आसीत् इति प्रयोगे युधिष्ठिरशब्दवाच्यः कश्चिदासीत् इति अस्माभिः बोधः अनुभूयते। इत्युक्ते कोऽर्थः, युधिष्ठिरः इति शब्दात् युधिष्ठिर इत्यानुपूर्वीरूपः शब्दः, तद्वाच्यः अर्थः इति द्वयं शक्त्या बोध्यते। तत्र शब्दः विशेषणतया भासते, अर्थस्तु विशेष्यतया भासते। अत एव युधिष्ठिरशब्दवाच्यः कश्चिदासीत् इति बोधः अस्माभिः अनुभूयते। एवं शास्त्रेऽपि अग्नेर्धक् इत्यादौ राजश्वेशुराद्यत् इत्यादि शास्त्रेषु च ये अग्न्यादिशब्दाः प्रयुक्ताः तेऽपि स्वीय आनुपूर्व्यां लोकप्रसिद्धार्थे च शक्ताः भवन्ति। तत्र लोके अर्थस्य विशेष्यत्वेऽपि शास्त्रे अर्थस्य विशेष्यत्वे व्याकरणकार्य असंभवात् अर्थः विशेषणं भवति, शब्दस्तु विशेष्यं भवति। अर्थः अर्थस्य अर्थात् शास्त्रीयकार्य असंभवात् सर्वथा त्यागो भवतु इति तु न शङ्क्यम्। उपस्थितस्य अर्थस्य विशेषणतया अन्वयसंभवे त्यागे मानाभावात् लक्षणया अज्ञार्थबोधक अज्ञाद्यर्थबोधक वह्यादिशब्दानां सर्वेषां ग्रहणे च प्रमाणाभावात् अग्न्यर्थबोधकः अग्निशब्दः एव अग्निशब्दस्य बोध्यो भवति। तथा च अग्निरूपार्थबोधकात् अग्निशब्दादेव ढक् प्रत्ययः इति सिध्यति। एवं राजश्वेशुराद्यत् इत्यादावपि एवं शब्दस्य शब्दात् अर्थस्य शब्द आनुपूर्व्याश्च उपस्थितौ, उपस्थितस्य शब्दस्य विशेष्यतया स्वीकारः,
अर्थस्य विशेषणतया अन्वयः यदा क्रियते तदा अर्थविशिष्टशब्दादेव कार्यं भवतीति कृत्वा कदापि अर्थरहितशब्दात् व्याकरणशास्त्रकार्यं न प्रसजति तेन अर्थवद्ग्रहणेनानर्थकस्य ग्रहणम् इति परिभाषा सिध्यति अतः एवं न्यायतः एव एषा सिद्धा परिभाषा सिद्धा तदर्थं स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रमपि नापेक्षितम् इति भाष्यकाराणाम् आशयः अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इत्यत्र अर्थशब्देन शास्त्रकृत्कल्पितार्थोऽपि गृह्यते इति एको अंशः अस्माभिर्ज्ञातव्यः तत्र वस्तुतः काचन शङ्का जायते प्रौढः इत्यत्र वृद्धिर्भवति प्रौढवान् इत्यत्र वृद्धिर्न भवति इत्युक्तं तत्र कारणं प्रऊढ इत्यत्र ऊढशब्दः अर्थवान् प्रऊढवान् इत्यत्र ऊढशब्दः अनर्थकः इति पूर्वं व्यवस्था दर्शिता परन्तु तत्र शङ्का जायते प्रऊढ इत्यत्र सुबुत्पत्तेः प्रागेव गतिकारकोपपदानां कुर्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इत्यनेन समासो भवति परन्तु सुबुत्पत्तेः प्राक्तनः यः ऊढशब्दः प्रातिपदिकमात्ररूपः तस्य लोके प्रयोगो नास्ति ततः अर्थबोधः नानुभूयते तथा सति प्रौढ इत्यत्र ऊढशब्दः अर्थवान् प्रौढवान् इत्यत्र ऊढशब्दस्तु अनर्थकः इति कथं निर्णयः उभयत्रापि ऊढशब्दः अनर्थक एव इति शङ्का तत्र समाधानम् एवं वक्तुं शक्यते शब्दानाम् अर्थः द्विविधः वर्तते लौकिकः शास्त्रीयश्चेति लोके प्रसिद्धः अर्थः लौकिकः शास्त्रकृत्कल्पितः अर्थः शास्त्रीयः अर्थः इत्युच्यते लोके सुप्तिङन्तरूपपदात् तद्घटितवाक्याद्वा यः अर्थः अस्माभिः बुध्यते सः लौकिकार्थः शास्त्रे प्रकृतिप्रत्ययाभ्यां केवलप्रकृतेर्वा केवलप्रत्ययाद्वा यः अर्थः शास्त्रकारैः कल्पितः सन् अस्माभिः बोध्यते सः शास्त्रीयः अर्थः शास्त्रकारैरपि कथं कल्पितः इत्युक्ते तत्र अन्वयव्यतिरेकौ कल्पयित्वा एतादृशप्रकृतिसत्त्वे एतादृश अर्थः प्रतीयते एतादृशप्रकृत्यभावे एतादृश अर्थः न प्रतीयते एतादृशप्रत्ययसत्त्वे एतादृश अर्थः प्रतीयते एतादृशप्रत्यय अभावे एतादृश अर्थः न प्रतीयते इति अन्वयव्यतिरेकौ प्रकल्प्य तादृश कल्पिताभ्याम् अन्वयव्यतिरेकाभ्यां प्रकृतिप्रत्ययोः अर्थं प्रकल्प्य तदनुसारेण शास्त्रप्रक्रिया निर्व्यूढा शास्त्रकृद्भिः अतश्च इदानीं वहधातोः अर्थः अस्ति तप्रत्ययस्य अर्थः अस्ति एवम् ऊढासु इति सुबन्तस्य अर्थः अस्ति तत्र सुप्रत्ययात् प्राग्वर्तिनः ऊढा इति प्रातिपदिकमात्रस्यापि एवं कल्पितः अर्थः अस्ति इति प्रऊढ इत्यत्र वृद्धिर्भवति अनया परिभाषया ऊढवान् इति शब्दैकदेशे ऊढशब्दे तु शास्त्रकृत्कल्पितार्थोऽपि नास्ति यतः स ऊढ इति न केवलं प्रत्ययः नापि केवला प्रकृतिः प्रत्ययैकदेशविशिष्टा प्रकृतिः अतः तत्र शास्त्रकृत्कल्पितार्थोऽपि नास्ति लौकिकार्थस्तु सर्वथा नास्त्येव अतः तत्र तु अनया परिभाषया प्रादुः ढोढ्येषु सूत्रेण वृद्धिः कदापि न भवति अतः अस्यां परिभाषायां न केवलं लौकिकार्थः किन्तु शास्त्रकृत्कल्पितार्थोऽपि ग्राह्यः
పరిభాషాయాం అర్థశబ్దేన శాస్త్రకృత్కల్పితార్థోపి గృహ్యతే ఇత్యత్ర ప్రమాణం కిమ్ ఇత్యుక్తే ఏవం భవతి సంఖ్యాయాః అతిశిదంతాయాః కన్ ఇతి సూత్రస్థం భాష్యం అత్ర ప్రమాణం. తత్ర సంఖ్యావాచకాత్ క్రీతాద్యర్థే కన్ ప్రచయో భవతి, తిశబ్దాంతాత్ షత్ శబ్దాంతాచ్చ కన్ ప్రచయః న భవతి ఇతి తస్య సూత్రస్య అర్థః. పంచభిః క్రీతం పంచకం ఇత్యాదౌ కన్ ప్రచయః భవతి, పంచకం ఇతి భవతి. తత్ర వింశత్యా క్రీతం ఇత్యర్థే తిశబ్దః తిశబ్దాంతః వింశతి శబ్దః, తస్మాత్ కన్ ప్రచయో న భవతి అతిశదంతాయాః ఇతి నిషేధాత్ తత్ర న భవతి. అతః సంఖ్యాయాః అతిశదంతాయాః సంఖ్యాయాః అతిశదంతాయాః కన్ ఇతి సూత్రేణ సంఖ్యావాచకాత్ కన్ ప్రచయో భవతి, త్యంతాత్ శదంతాచ్చ చ కన్ ప్రచయో న భవతి ఇత్యర్థః. తదనుసారేణ ఉదాహరణాని చ దృష్టాని. తత్ర అతిశదంతాయాః కన్ ఇతి నిషేధ విషయే వార్తికారేణ శంకాకృతః. తత్ర డతేశ్చ డతేశ్చేతి వక్తవ్యం, కతిభిః క్రీతం కతికం ఇతి. కతిభిః క్రీతం కతికం ఇత్యత్ర కతి ఇతి తిశబ్దాంతః వర్తతే. తత్ర కన్ ప్రచయః ఇష్టః కతిభిః క్రీతం కతికం ఇతి. పరంతు తియంతత్వాత్ కన్ ప్రచయ నిషేధః ప్రాప్నోతి. నిషేధం బాధిత్వా కన్ ప్రచయ సిద్ధ్యర్థం డతేశ్చేతి వక్తవ్యం ఇతి వార్తికారేణ ఉక్తం. తత్ర సమాధానముక్తం అర్థవత్ గ్రహణాత్ సిద్ధం. అర్థ అతిశదంతాయాః కన్ ఇత్యత్ర అర్థవత్ గ్రహణ పరిభాషా బలాత్ అర్థవత్యంతే ఏవ అయం నిషేధః భవతి, అనర్థగత్యంతే అయం నిషేధః న భవతి. కతి ఇత్యత్ర డతి ప్రత్యయే యః తిశబ్దః సః అనర్థకః. సప్తతి షష్టి ఇత్యాది శబ్దేషు విద్యమానః తిశబ్దస్తు అర్థవాన్. అతః తత్ర అర్థవద్గ్రహణ పరిభాషయా డతి ప్రత్యయాంత కతి శబ్దస్థలే నిషేధః న ప్రవర్తతే ఇతి సమాధానముక్తం. అనంతరం పునః శంకాకృత ఏవం నయుక్తం, కేవలేన ప్రత్యయేన అర్థః న గమ్యతే, కేన తర్హి సప్రకృతికేన. అత్ర కతి ఇతి తి ఇతి ప్రచేరు వింశతి సప్తతి నవతి అశీతి ఇత్యాదౌ తి ఇతి ప్రత్యయః తస్త్ర అర్థః నాస్తి. యతః తేషాం లోకే స్వతంత్ర ప్రయోగాభావాత్ తేషాం అర్థః నాస్తి. అతః అర్థవద్గ్రహణ పరిభాషా తత్ర న ప్రవర్తతే. అతః న ప్రవర్తతే ఇతి కృత్వా డతేశ్చ ఇత్యత్రాపి నిషేధ ప్రాప్నోతి, తద్వారణార్థం పరిభాషా కర్తవ్యా ఇతి వార్తికకారస్య ఆశయః. తర్హి తత్ర ప్రశ్నః కృతః, ప్రచయస్థలే యది న భవతి తర్హి కుత్ర అర్థవత్ పరిభాషా భవతి ఇత్యుక్తే, ఏషా పరిభాషా యాన్ని ఏతాని శబ్దసంఘాతగ్రహణాన్ని తత్రైవ ప్రవర్తతే ఏషా పరిభాషా. శబ్దసంఘాతగ్రహణాన్ని ఇత్యుక్తే ప్రకృతి ప్రత్యయ సంఘాత రూపం యత్ర నిర్దిశ్యతే తత్రైవ ఏషా పరిభాషా ప్రవర్తతే, నతు కేవలం ప్రత్యయగ్రహణస్థలే న భవతి ఇతి. అతః అర్థవత్ డతేశ్చ ఇది వక్తవ్యమేవ వా ఇతి అనంతరం శంకాయాం జాతాయాం భాష్యకారేణ ఉక్తం అర్థవద్గ్రహణాత్ సిద్ధం. కుతః ఇత్యుక్తే అత్ర ప్రత్యయోపి అర్థవానేవ కథం అన్వయవ్యతిరేకాభ్యాం అన్వయవ్య శాస్త్రకృత్కల్పితాభ్యాం అన్వయవ్యతిరేకాభ్యాం ప్రకృతి ప్రత్యయోరపి అర్థ అస్తి. అతః
अर्थवत्वात् अर्थवद्ग्रहणपरिभाषा प्रवर्तते अर्थवत्तियन्ते सप्ततीत्यादौ निषेधः भवति अतः तत्र कं प्रचयो न भवति विंशति कति इत्यादौ तिशब्दः अनर्थकः तत्र तु अतिशीदन्तायाः कन्यति निषेधः न प्रवर्तते अतः तत्र संख्यायाः इति विधिवाक्येन कन् प्रचयः भवति कतिकम् इत्यादिरूपं सिध्यति इति समाधानम् उक्तं तत्र भाष्ये तत्र कयटेनाप्युक्तं शास्त्रव्यवस्थाहेतुः अन्वयव्यतिरेकगम्यार्थः अत्र आश्रीयते इति कयटेन उक्तम् इत्युक्ते लोक तेषां प्रकृतिप्रत्यययोः पृथक् स्वतंत्रतया प्रयोगाभावेपि लोकप्रसिद्धार्थाभावेपि शास्त्रप्रक्रियानिर्वाहाय अन्वयव्यतिरेककल्पितार्थः अस्ति सः अत्र शास्त्रप्रवृत्तौ नियामकः प्रयोजकः भवत्येव इति कयटस्य आशयः इयं परिभाषा विशिष्टरूपोपादाने एव प्रवर्तते अर्थात् यत्र विशिष्टरूपोपादानं नास्ति केवलवर्णग्रहणम् अस्ति तत्र इयं परिभाषा न प्रवर्तते आनुपूर्वीविशेषविशिष्ट शब्दस्वरूपोपादानमेव अस्याः परिभाषायाः मूलम् अत एव वर्णग्रहणे इयं परिभाषा न प्रवर्तते इति सिद्धान्तः अयं विषयः लस्य इति सूत्रभाष्ये निर्धारितः वर्तते तत्र लस्य इति सूत्र लस्य स्थाने तिबादय स्युः इति बोधयति एवं सूत्रकरणे लुनाति लभते इत्यत्रापि लकारः श्रूयते तत्र तस्य स्थानेपि तिबादयः स्युः इति शङ्कां मनसि निधाय लादेशे सर्वप्रसङ्गः अविशेषात् इति वार्तिककारेण उक्तं तत्र अर्थवद्ग्रहणात् सिद्धम् इति समाधानञ्च उक्तम् अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषया अत्र निर्वाहो भवति यः लकारः अर्थवान् भवति धातोः परतया वर्तमानाद्यर्थेषु यः लडादिः विहितः तत्र विद्यमानः लकारः अर्थवान् लुनाति लभते इत्यत्र विद्यमानः लकारस्तु अनर्थकः अतः अस्य स्थाने तिबादयो न भवन्ति इति समाधानम् एकदेशिना उक्तम् अत्र समाधानमुक्तम् अर्थवद्ग्रहणात् सिद्धमिति चेत् तन्न वर्णग्रहणमिदं न चैतद्वर्णग्रहणेषु भवति अर्थवद्ग्रहणे नानर्थकस्य इति तस्मात् विशिष्टग्रहणं कर्तव्यम् इति वार्तिककृता उक्तं तस्य अर्थः वर्णग्रहणेषु एषा परिभाषा न प्रवर्तते किन्तु अर्थविशेषविशिष्ट आनुपूर्वी यत्र आनुपूर्वीविशेषविशिष्टशब्दः यत्र निर्दिष्टः तत्रैव अर्थवद्ग्रहणपरिभाषा प्रवर्तते परन्तु अत्र केवलं लस्य इति वर्णमात्रनिर्देशः आनुपूर्वीविशेषः अत्र नास्ति अतः अत्र अर्थवद्ग्रहणपरिभाषा न प्रवर्तते तस्मात् विशिष्टग्रहणं कर्तव्यम् इत्युक्ते अर्थविशेषविशिष्ट लस्य स्थाने तिबादयो भवन्ति इति वक्तव्यम् इत्युक्ते लकारः कर्तरि कर्मणि भावे च विहितः तथा च कर्तृकर्मभावाद्यर्थबोधविशिष्टलस्यस्थाने एते तिबादयो भवन्ति न तु यस्य कस्यापि लकारस्य स्थाने इति बोधनाय विशिष्टग्रहणं कर्तव्यम् इति उक्तं ततः विशिष्टग्रहणमपि मास्तु इत्यभिप्रायेण धातोः इति पूर्वस्मात् अनुवर्तते तेन धातोर्विहितस्य लस्य स्थाने तिबादयो भवन्ति इत्यर्थः भवति परन्तु
लुनाति लभते इत्यत्र यः लकारः सः धातोः विहितः न किन्तु स्वतन्त्रो लकारः तस्य न भवति अच् लु इत्यादौ यः लकारः धातोर्विहितः लकारः वर्तते तस्य स्थाने तु तिबादयो भवन्ति अतः धातोः इत्यनुवृत्त्यैव सिद्धे विशिष्टग्रहणमपि न कर्तव्यम् इति भाष्ये लस्येति सूत्रभाष्ये उक्तं ततश्च एषा परिभाषा विशिष्टरूपोपादानस्थले एव प्रवर्तते वर्णग्रहणे न प्रवर्तते इति अस्मात् भाष्यात् स्पष्टतया ज्ञायते एतन्मूलकमेव येन विधिः तदन्तस्य इत्यत्र भाष्ये पठ्यते अलैवानर्थकेन तदन्तविधिः इति इदानीम् अनर्थकेन चेत् तदन्तविधिः अलैव अलै अनर्थकेन चेत् तदन्तविधिः अलैव इति तत्र उक्तं यथा हन् ग्रहणे प्लीहन् शब्दस्य ग्रहणं मा भूत् इत्यादि सिद्ध्यर्थम् एवं तत्र उक्तं तत्र अल् स्थले अल् ग्रहणस्थलेपि एषा परिभाषा यदि प्रवर्तेत अल्ग्रहणेपि एषा अल्ग्रहणे एषा परिभाषा न प्रवर्तते इति कृत्वा सार्धकस्थले अनर्थक अल्ग्रहणे च येन विधिस्तदन्तस्य इति सूत्रं प्रवर्तते इति कृत्वा तत्र अनर्थकेन इति अनर्थकेन अला इति ग्रहणं सार्थकं भवति अन्यथा तु अल्ग्रहणेपि अर्थवद्ग्रहणपरिभाषा यदि प्रवर्तेत तदा एतद्वचनम् अलैव अनर्थकेन तदन्तविधिः इति वचनम् अपूर्वतया वक्तव्यं स्यात् परन्तु अल्ग्रहणे एषा परिभाषा न प्रवर्तते इति कृत्वा अल् स्थले अनर्थकेऽपि अनर्थकाल्ग्रहणस्थलेऽपि शास्त्रीयकार्यं तदन्तविध्यात्मककार्यं भवतीति कृत्वा तेन सिद्धा एव सिद्धमेव एतद्वार्तिकम् अथवा एषा परिभाषा इति तद्ग्रन्थस्य आशयः अपि च एषा परिभाषा अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषा वर्णग्रहणेऽपि यदि स्यात् तदा इकोयडचीत्यादिसूत्राणि कुमारी आगच्छति कुमारी आगच्छति इत्यादौ एव प्रवर्तेरन् कुतः तत्र कुमारी इत्यत्र ईकारः ङीब्रूपः वयसि प्रथमे सूत्रेण निष्पन्नः ङीब्रूपः स्त्रीत्वरूपार्थबोधकः आगच्छति इत्यत्र आङ् उपसर्गत्वात् अर्थद्योतकः अतश्च उभयोः द्योत्यार्थेन अर्थवत्वात् अर्थवद्ग्रहणपरिभाषया अर्थवति अर्थवतः ईकारस्य इकोयणचीतिसूत्रेण यणादेशो भवति कुमारी आगच्छति इति भवति परन्तु इति उवाच इत्यत्र इति शब्दे यः इकारः वर्तते इति शब्दे तकारादुत्तरं यः इकारः वर्तते सः अनर्थकः तादृश अनर्थक इकारस्य इकोयणचीतिसूत्रेण यणादेशो न स्यात् तस्य अनर्थकत्वात् अतः एषा परिभाषा वर्णग्रहणे न प्रवर्तते किन्तु विशिष्टरूपोपादाने एव प्रवर्तते इति अवश्यं स्वीकार्यं तत्र प्रमाणञ्च लस्येति सूत्रभाष्यं पूर्वमेव प्रदर्शितम् एतत् परिभाषाविषये केचित् एवं वदन्ति भाष्यकारोक्तयुक्तिमूलकत्वाङ्गीकारापेक्षया स्वं रूपम् इति सूत्रार्थ अनुवादकत्वम् अथवा सूत्रसिद्धत्वस्वीकार एव वरम् इति अन्ये केचित् व्रश्च भ्रश्च सृज मृज यज राजभ्राज छशांशः इति सूत्रे राजेः पृथक् भ्राजिग्रहणात् एषा परिभाषा सिद्धा नाम ज्ञापिता इति वदन्ति अन्ये केचित् टिड्ढाणैः सूत्रे अञ्ग्रहणेनैव सिद्धे ठञ्ग्रहणम्
अर्थवत्परिभाषायाः ज्ञापकम् इति च वदन्ति इति सर्वे विषयाः परिभाषेन्दुशेखरव्याख्यानप्रौढमनोरमा शब्दरत्नादिग्रन्थद्वारा ज्ञातव्याः। एतावत्पर्यन्तम् अर्थवद्ग्रहणपरिभाषाविषये परिभाषेन्दुशेखरे ये ये अंशाः प्रतिपादिताः ते सर्वेपि अस्माभिः एतावत्पर्यन्तं ज्ञाताः।